गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा
गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः।
चक्रं त्रिशूलं ढमरुं गदां च पद्मासनस्थं ऋषिदेववन्दितं दत्तात्रेयध्यानम् अभीष्टसिद्धिदम्। తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. మూలాధారే వారిజ పద్మే సచతుష్కే వంశం శంసం వర్ణ విశాలై సువిశాలైః రక్తం వర్ణం శ్రీ భగవతం గణనాథం दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। स्वाधिष्ठाने षट्दलपद्मे तनुलिङ्गे बालान्तैस्तत्वर्णविशालै सुविशालैः पीतं वर्णं वाक्पतिरूपं द्रुहिणं तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। नाभौ पद्मे पत्रदशाङ्के ढपवर्णे लक्ष्मीकान्तं गरुडारूढं मणिपुरे नीलवर्णं निर्गुणरूपं निगमाक्षं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। हृत्पद्मान्ते द्वादशपत्रे कठवर्णे अना लाइट పెట్టండి पत्रे स्वरवर्णे मायाधीशं जीवशिवं तं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। चक्रे भ्रुकुटिस्थाने द्विदलान्ते हंक्षं बीजं ज्ञानसमुद्रं गुरुमूर्ति కలశం చెంబులన్నీ ఉన్నాయి కదా, వాటికి పసుపు కుంకుమ పెట్టి చుట్టూ పెట్టి ఆ నీటిలో కూడా కొంచెం పసుపు కుంకుమ వేసి అక్షంతలు వేసి
పువ్వు వేసి చెయ్యి సహిత సర్వే కలాశం సమాస్థితః సావిత్రి సావిత్రి శాంతి పుష్టీకరే తథా ఆయంతు యామి దేవభూయామి పూర్వస్వః వరుణమావాహయామి స్థాపయామి పూజయామి ధ్యానం సదా గోవిందనామ సంకీర్తనం హరణం